अनादिनिधनं विष्णुं सर्वलोकामहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूताभवुद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकातमो मतः यद्भक्तया पुण्डरीकाक्षं स्तवैरर्चन्नरः सदा परमं यो महत्तेजा परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणं पवित्रं यो मङ्गलानं च मङ्गलं दैवतं देवतानं च भूतानं जोऽव्ययपिता यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यन्ति पुनरेवायुगक्षये तस्य लोके प्रधानस्य जगन्नाथस्य भूपति विष्णुर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नम्नं सहस्रस्य वेदव्यासः महामुनिः छन्दोनुष्टुप् तथा देव भगवन् देवकीसुतः अमृतं शुद्भवो बीजं शक्तिर्देवाकिनन्दनः त्रिसामा हृदयं तस्य संस्त्यर्थी विनियुज्यते विष्णु जिष्णु महाविष्णु प्रभविष्णु महेश्वरम् अनेकारूपदैत्यन्तं नमामि पुरुषोत्तमम्।